श्री गणेशाय नमः। अस्य श्री राम रक्षा स्तोत्र मंत्रस्य उदकौशिक ऋषिः श्री सीतारामचंद्र देवता अनुषभ छंदः श्री सीतावती श्रीमद् हनुमान कीलकम् श्री सीतारामचंद्र प्रीत्यर्थे जपे विनियोगः प्रसन्न वाहांगारूढ़ मुख कमल సారీ అయ్యగారికి కూడా దక్షిణ ఇచ్చేదంటే ఇక్కడ ఇవ్వండి, మళ్ళీ తర్వాత అయ్యగారు వెళ్ళిపోతారు తొందరగా భాస్గా. సో దక్షిణ ఏమని ఇచ్చేదంటే ఇక్కడ ఇవ్వండి. राम रक्षां पटे प्राणा पापनि सर्वकामदा शिरो मे राघव पातु पानं दशरथामजः कौसल्येयो वृषौ पातु विश्वामित्रप्रियश्रुति प्राणं पाटवकत्रात मुखं सौमित्रिवत्सलः चिह्नं विद्यानिधिं पातु कंठं वरदवन्दितः स्कंदौ दिव्यायुधं पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिं पातु हृदयं चामदग्निभिः मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेश कटिं पातु रक्षाकुलविनाशकृत् चारुणी सेतकृत् पातु चंगे दशमुखान्तकः पादौ विभीषण श्रीद पातु रामकिलं वपुः एतां रामबलो भेतां रक्षां यक्षुकृतिपते सचिराय सुखी पुत्रे विजयी विनयी भवेत् पातालभूतल व्योम चारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनाममिति रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यन्ते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण राम नाम्नामि रक्षितम् यः कण्डे तरये तस्य करस्ता सर्वसिद्धयः वज्रपञ्जरनाम् नेदम् यो राम कवचम् स्मरे अव्याहताः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यः स्वप्ने राम रक्षामि मामरः तदा निगतवान् भ्रातः